ओम श्री परमात्मने नमः। गीताभ्यासे 11-43 पितासि लोकस्य चराचरस्य। पितासि लोकस्य चराचरस्य। पिता असि लोकस्य चर अचरस्य। त्वमस्य पूज्यश्च गुरुर्गरीयान्। त्वम् अस्य पूज्यः च गुरुः गरीयान्। न त्वत्समोऽस्त्यभ्यधिकः कुतोऽन्यो न त्वत्समः अस्ति अभ्यधिकः कुतः अन्यः। लोकत्रयेऽप्यप्रतिमप्रभाव। लोकत्रये अपि अप्रतिमप्रभाव. वाक्यांशः विश्लेषणम्. I have the columns here. कर्तृपदीयाः, कर्मपदीयाः, अन्ये सुबन्ताः, विधेयाः, अव्ययान्, कृदन्ताः, तिङन्ताः. त्वम् अस्य लोकस्य चराचरस्य पिता असि. पूज्यः गरीयान् गुरुः च असि. अप्रतिमप्रभाव. त्वत्समः लोकत्रये अपि न अस्ति. अन्यः अभ्यधिकः कुतः. अन्वेषः शब्दाभ्यासः. त्वम् अस्य लोकस्य चराचरस्य पिता असि. त्वं युष्मत् सर्वनाम प्रथमा एकवचनम्. अस्य इदं सर्वनाम अत्र पुल्लिङ्गं षष्ठी एकवचनं. लोकस्य लोक वर्ल्ड पुल्लिङ्गं षष्ठी एकवचनं. चराचरस्य चराचर विशेषणम् अत्र नपुंसकलिङ्गं षष्ठी एकवचनं. चरं च अचरं च इति चराचरं समाहारद्वन्द्वः. पिता पितृ फादर पुल्लिङ्गं प्रथमा एकवचनम्. असि अस् धातोः लटि मध्यमपुरुषः एकवचनम्. अस् असंग भुवि टू बी टू एक्सिस्ट. अदादि द्वितीयगणीयः परस्मैपदी अकर्मकः सेट्. पूज्यः गरीयान् गुरुः च असि. पूज्यः पूज्य वेनरेबल विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं. गरीयान् गरीयस् विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं. गरीयस् हेवियर वेटियर मोर इम्पॉर्टेंट. कंपैरेटिव ऑफ गुरु. मतिरेव बलात् गरीयसि. वृद्धस्य तरुणी भार्या प्राणेभ्योऽपि गरीयसि. श्रुतिश्च लक्षणाया गरीयसि इति उच्यते. गुरुः गुरु प्रिसेप्ट विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं. च एंड अव्ययम्. अप्रतिम प्रभाव विशेषणं पुल्लिङ्गं संबोधनम् एकवचनं. न प्रतिमम् इति अप्रतिमं न तत्पुरुषः. अप्रतिमः प्रभावः यस्य सः अप्रतिम प्रभावः बहुव्रीहि. प्रतिम प्रतिमीयते इति प्रतिम उपपदयुतं विशेषणं. न प्रतिमीयते इति अप्रतिम अनकम्पेरेबल इनकम्पेरेबल व्हाटएवर. प्रभावः इन्फ्लुएंस. लोकत्रये अपि त्वत्समः न अस्ति. लोकत्रये लोकत्रय विशेषणम् अत्र नपुंसकलिङ्गं सप्तमी एकवचनं. लोकानां त्रयं लोकत्रयं. लोकानां लोक पुल्लिङ्गं षष्ठी बहुवचनं. लोकः लोक्यते असौ लोक घय. द वर्ल्ड a division of the universe. Roughly speaking, there are three lokas: Swarga, Prithvi and Patal. But according to fuller classification, the lokas are 14. 7 higher regions rising from the earth, one above the other. That is Bhurloka, Bhuvarloka, Swarloka, Maharloka, Janarloka, Taparloka and Satyaloka or Brahmaloka. And 7 lower regions descending from the earth, one below the other. That is Atala, Vitala, Sutala, Rasatala, Talatala, Mahatala and Patala. Trayam, set of 3. Api, also. Avyayam. Tvatsamaha. Tvatsama Visheshanam. Atra Pullinga Prathama Ekvachanam. Tvaya Samaha Tvatsamaha. Equal to you. No, no, not. Avyayam. Asti. As dhatoh lati प्रथम पुरुषः एकवचनम्. अस् असंग भुवि टू बी टू एक्सिस्ट. अदादि द्वितीयगणीयः परस्मैपदी
अकर्मकः सेट्. अन्यः अभ्यधिकः कुतः. अन्यः अन्यत् अनदर सर्वनाम. अत्र पुल्लिंगम प्रथमा एकवचनम्. अभ्यधिकः अभ्यधिक सर्पासी विशेषणम्. अत्र पुल्लिंगम प्रथमा एकवचनम्. कुतः कुतस् इंडिक्लाइनेबल. फ्रॉम वेयर व्हेंस. कस्य त्वं वा कुतः आयातः. वेयर एल्स इन व्हाट अदर प्लेस. लाइक दैट. अन्वयार्थः ओवरऑल मीनिंग. त्वम् अस्य लोकस्य चराचरस्य पिता असि. You are the father of everything in this world. All that moves, chara, and that does not move, achara. Pujyaha Gariyan Guruhu च असि. You are venerable, Pujyaha, and its most revered teacher, Gariyan Guru. Apratima Prabhava. Oh, being of matchless greatness. Lokatrayapi Tvatsamaha na asti. There is none equal to you in the three worlds. Anyaha abhyatikaha kutaha asti. How then could there be another greater than you? Chando Vishleshana. Pitasi lokasya characharasya. Ekadasha aksharaणि. Pitasi. Eka dve eka. Lokasya. Dve dve eka. Characha. Eka dve eka. Rasya. Dve dve matraha. So ekadve eka jabhana taraja jabhana jataja gaga ganaihi upendra vajra vrutam tvamasya pujyasya gurur gariyan ekadasha aksharani. Tvamasya eka dve eka pujyasya dve dve eka gururga eka dve eka yan riyan dve dve matraha. Again, Jabhana, Tarajat, Jabhana. Jata ja gaga ganaihi upendra vajra vrutam. Natvat samostyabhyadhika kutonyo. Natvat sa dve dve eka. Mostyabhya dve dve eka. Dhika ku eka dve eka. Tonyo dve dve matraha. ताराजा ताराजा जभान ततज गग गणैहि इंद्रवज्रा वृत्तम. लोकत्रयप्य प्रतिम प्रभाव. एकादश अक्षराणि. लोकत्र द्वे द्वे एका. ये प्यप्र द्वे द्वे एका. किमप्र एका द्वे एका. भाव द्वे द्वे मात्राः. ताराज ताराज जभान ततज गग गणैहि इंद्रवज्रा वृत्तम. So how is that? Upendra Vajra, Indra Vajra. So अस्मिन् एकादशाध्याये त्रिचत्वारिंशत्तमे श्लोके उपजातिश्छन्दः. स्वाध्याय, notes of study, self-study. Arjuna's mention, Tvam asya lokasya characharasya pita asi. You are the father of this world, everything in this world, of all that moves and that does move, has been already endorsed by Sri Krishna himself in Mayadhyakshena Prakriti Suyate Sacharacharam 9-10. The mention Tvatsamahana asti. There is none equal to you. Anya abhyadikaha kuta asti. How then could there be another greater than you? Brings to mind the Olympics 2024, which are going on right now. When a winner wins by a distance, this quote applies. That was Tvatsamahana asti. There is none equal to you. That's why you are that much ahead. Anyaha abhyadikaha kuta asti. How then could there be another greater than you? Of course, there is no question of vying with the divinity. If at all, we seek His grace. Shubhamastu.